श्री हनुमान बडबानल स्तोत्रम्। ॐ अस्य श्री हनुमत् बडबानल स्तोत्र महामन्त्रस्य श्री रामचन्द्र ऋषिः श्री बडबानल हनुमान देवता मम समस्त रोग प्रशमनार्थम् आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं समस्त पापक्षयार्थं श्री सीतारामचंद्र प्रीत्यर्थं हनुमद्बडबानल स्तोत्र जपं करिष्ये। ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते प्रकट पराक्रम सकल द्विजमंडल यशोवितान धवलीकृत जगत्त्रय वज्रदेह रुद्रावतार लंकापुरी दहन उमा अनल मंत्र उदधि बंधन दशशिर कृतांतक सीताश्वासन वायुपुत्र अंजनी गर्भ संभूत श्री राम लक्ष्मणानंदकर कपिसैन्य प्राकार सुग्रीव साहाय्य करण पर्वतोत्पाटन कुमार ब्रह्मचारीन् गंभीरनाद सर्वपापग्रहवारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर द्व्याहिकज्वर त्र्याहिकज्वर चातुर्धिकज्वर संतापज्वर विषमज्वर तापज्वर महेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्ष राक्षस भूत प्रेत पिशाचान् उच्चाटय उच्चाटय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां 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 औं सौं एहि एहि। ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्री महाहनुमते श्रवणचक्षुर्भूतानां शाकिनी डाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय। ॐ ह्रां ह्रीं ॐ नमो भगवते श्री महाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरःशूल गुल्मशूल सर्वशूला निर्मूलय निर्मूलय नागपाश अनन्तवासिकी तक्षक कर्कोटक कालीयान् यक्षकुल जलगत विलगत रात्रिञ्चर दिवाचर सर्वान् निर्विषं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय स्वमंत्र स्वयंत्र स्वविद्यः प्रकटय प्रकटय सर्वारिष्टान् नाशय नाशय सर्वशत्रून् नाशय नाशय असाध्यं साधय साधय। ॐ फट् स्वाहा। इति श्री विभीषणकृत हनुमद्बडबानल स्तोत्रं सम्पूर्णम्।